गन्धे च शब्दे परसे च योगिनी सत्यग्रजस्तमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराहि धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मीं च सदा रक्षतु नारायणी सर्वदा श्रीदेव्यामाधर्मस्तु ओम तस्या ओम तस्याः ओम सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधि जगन्ना वै चन्द्ररूपिण्यै सुखा वै सततं नमः कल्याणै प्रणतावृद्धै सिद्धै कुर्मो नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः सततं नमः कल्याणै प्रणतावृद्धै सिद्धै कुर्मै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सत्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः दुर्लभं श्रीरङ्गलास्तस्य पाठनमस्तु ओम तस्याः ओम सर्वमङ्गलमङ्गल्ये